नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयातिरतरच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्मकृताय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुकगं सत्यं वरं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं दावत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिः सक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुगाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानितोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मदीपमतितीर्षदां समुदं संसारिणां करुणयाकपुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनाम्। मूगं करोति वाचालं भङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः स्वाङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरा असुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म वासदां पुरतो मम। भूतेर्महद्भिर्य इमा पुरो विभू निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलं गृहीष्ट भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ त्रयोदशोऽध्यायः। सूत उवाच निशम्य कौशारविणोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभावो भगवत्यदोक्षजे प्रष्टुं पुनस्तं विदुरप्रचक्रमे। विदुर उवाच केते प्रचेतसो नाम कस्यापत्यानि सुव्रतां कस्यान्ववाये प्रख्याताः कुत्र वा सत्रमासदान् मन्ये महाभागवतं नारदं देवदर्शनं येन प्रोक्तक्रियायोगः परिचर्या विधिर्हरेः स्वधर्मशीलै पुरुषैर्भगवान् यज्ञपूरुषकां युज्यमानो भक्तिमदा नारदेनेरिदः किल यासा देवर्षिणा तत्र वर्णिता भगवत्कथाः मह्यं शुश्रूषवे ब्रह्मन् कार्ष्णेनाचष्टमर्हसि। मैत्रेय उवाच ध्रुवस्य चोल्कलपुत्रः पितरि प्रस्थिदेवनं सार्वभौमश्रियं नैचत् अधिराजासनं पितुः स जन्मनोपशान्तात्मा निसङ्गसमदर्शनः ददर्श लोके विददम् आत्मानं लोकमात्मनि आत्मानं ब्रह्मनिर्वाणं प्रत्यस्मिद विग्रहम् अवबोधरः सैकात्म्यम् आनन्दम् अनुसन्ददम् अव्यवचिन्न योगाग्निर्दिग्धकार्ममलाशयः स्वरूपवरूढन्दादो नात्मनोऽन्यं तदैक्षतां जडान्तर्बधिरोन्मत्तं मूगाकृतिरत्ममन्मदी लक्षितपदिबालानां प्रशान्तार्चिरवाणलः मत्वा तं जडमुन्मत्तं कुलवृद्धा समन्द्रिणः वत्सरं भूपदिं चक्रुर् अव्यासं भ्रमे सुतं सर्वीतिर्वत्सरस्येष्टा भार्यासुदषडात्मजान् पुष्पार्णं तिक्मकेदुं च ईशमूर्जं वसुं जयं पुष्पार्णस्य प्रभा भार्या दोषा च द्वे बभूवधुः प्रातर्मध्यन्दिनं सायं इति ह्यासन् प्रभासुदाः प्रदोषो दिशदो व्युष्ट इति दोषासुदास्त्रयः व्युष्टः सुदं पुष्करण्यां सर्वतेजः समाददे स चक्षुः सुदमाक्यूद्यां पत्न्यां मनुमपापः मनोरः सुदमहिषि विरज्जानड्वलासुतान् पुरुं कुत्स्नं त्रिदं द्युक्नं सत्यमन्दं मृदं व्रतम् अग्निशोडं ममिति रात्रं प्रद्युप्नं शिबिमुल्मकम् उल्मुको जनयत्पुत्रान्
पुष्करिण्यां जडुतमान् हङ्गं सुमनसं ख्यादिं क्रदो मङ्गिरसं गयं सुनिधाङ्गस्य या पत्नी सुषुवेवेन मुल्बणं यद्दौ शील्यात् स राजर्षिर्निर्विण्णो नगरित्पुरात् यमङ्गशेबुकुपिता वाग्वजा मुनयः किल गदासोस्तस्य भूयस्ते मम धुर्दक्षिणं करम् अराजके तदा लोके बस्युभिपीडिता प्रजाः जातो नारायणं शेन पृदुराध्यक्षिदीश्वर विदुर उवाच तस्य शीलनिधे साधोर्ब्रह्मण्यस्य महात्मनः राज्ञः कदं बुभूष्टाष्टो प्रजायद्विमनाययौ किं वराहप्पेन उद्दिश्य ब्रह्मण्डमयुज्ययन् दण्डव्रतद्धरे राज्ञी मुनयो धर्मकोविदाः नावध्येय प्रजापालक प्रजाभिरक्षवानपि यदस्यौ लोकपालानां बिभर्त्योजस्वतेजसाम् एतद्वाक्याखि मे ब्रह्मन् सुनीधात्मजचेष्टिदं श्रद्धदानाय भक्ताय त्वं परावरवित्तमः मैत्रेय उवाच अङ्गोष्वमेधं राजर्षि आहारचारमहाक्रतुं राजक्मुर्देवदास्तस्मिन् इन्नाकूदब्रह्मवादिभिः तमोचुर्विस्मितास्तत्र यजमानमधर्द्विजः हवीषी हूयमानानि न ते गृह्णन्ति देवताः राजन् हवीष्य दुष्टानि श्रद्धया साधितानि ते छन्दांस्य यादयामानि योजितानि धृतव्रतैः न वेदितामेकदेवानां हेलनं वयमण्वपि यन्न गृह्णन्ति भागान् स्वान्ये देवा कर्मसाक्षिणः मैत्रेय उवाच अङ्गोद्विजवच श्रुत्वा यजमानसुदुर्मनाः तत्प्रष्टुं वृज्यजध्वाजं सदस्यास्तदनुज्ञयां नागचन्द्याकुदा देवा न गृह्णन्ति गृहानिह सदस्सस्तपतयो बुरुद किमवद्यं मया कृतं सदस्सप्तपय ऊचुः नरदेवेक भवदो नाकं तावन्मना कृत्स्थितम् अस्त्येकं प्रोक्तनान्मखं यदि ह्येदृक्तमत्वमप्रजः तदा साधय भद्रं ते आत्मानं सुप्रजं नृप इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुक् तदा स्वभावगितेनानि गृह्णे नश्यन्ति दिवकौसौ यद्यज्ञपुरुष साक्षात् अपत्याय हरिर्वृतः तांस्तान् कामान् हरिर्दद्यान् आद्यान् यान् कामयदे जनः आराधितो यदैवैष तदा पुंसां हलोदयः इति व्यवसिता विप्रा तस्य राज्ञ प्रजातये पुरोडाशं निरवपन् क्षिपिविष्टाय विष्णवे तस्मात् पुरुष उत्तस्तौ हेममाल्यमलाम्बरं हिरण्मये पात्रेण सिद्ध आदाय पायसं स विप्रानुमदो राज गृहीत्वाञ्जलिनौदजम् अवक्राय मुदा युक्तः प्रादात् पत्न्या उदादरीः सा तल्पुं सवनं राज्ञी प्राश्य वै पर्युदाददे गर्भं काल उपावृत्ते कुमारं सुषुवे प्रजा सबाल एव पुरुषो मातामहन्मनुव्रतः अधर्मांशोद्भवं मृत्युं तेनाभवद्धार्मिकः सशरासनमुद्यम्य मृगयुर्वनगोचरः हन्त्य साधुर्मृगान् दीनान् वेणोनाव्यदजौ जनः आक्रीडे क्रीडतो बालान् वयस्यानत्तिदारुणः प्रसह्यन्निरनुक्रोशः पशुमारमारयद् तं विचक्ष्य खलं पुत्रं शासनैर्विविधैर्नृपः यदा न शासितुं कल्पो वृषमासीत् सुमुर्मदाः प्रायेणाभ्यर्चितो देवो ये प्रजागृहमेदिनः कदपत्यभृदं दुःखं येन विदन्ति दुर्भरं यदः पापीयसीकृतिरधर्मश्च महान् नृणां यदो विरोध सर्वेषां यदा आदिरनन्दकः कस्तं प्रजापदेशं वै मोकबन्धनमात्मनः पंडितो बहुमान्येते यदार्था क्लेशदा गृहाः कदपत्यं वरं मन्ये सदपत्याश्च्युतां पदात् निर्विदेद्यद गृह्णादैर् अत्यो यत्क्लेशनिवका गृहाः एवं स निर्विण्णमननृपो गृहा निशीद उद्धाय महोदयोदयात् अलं वदिद्रोऽनुपलक्षितो नृभिर्हित्वा गदो वेन शुभं प्रसुप्ताम् विज्ञाय निर्विद्य गदं पदिं प्रजाः पुरोहिता मातृसुहृद्गणादयः विजिक्षुकुर्वीव्यामदिशोककादरा यदा निगूढं पुरुषं कुयोगिनः अलक्षयन्तः पदवीं प्रजापतेर्हदोद्यमा प्रत्युपसृत्य ते पुरीं ऋषीन् समेदानभिवन्द्य साश्रवो न्यवेदयन् पौरवभ्रतृविप्लवम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे त्रयोदशोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।